श्री गणेशाय नमः। अथ श्री सूर्यनारायणाष्टोत्तरशतनामावलिः। ॐ नित्यानन्दाय नमः। ॐ निखिलागमवेद्याय नमः। ॐ दीप्तमूर्तये नमः। ॐ सौख्यदायिने नमः। ॐ श्रेयसे नमः। ॐ श्रीमते नमः। ॐ सुप्रसन्नाय नमः। ॐ ऐं इष्टार्थदाय नमः। ॐ सम्पत्कराय नमः। ॐ हिरण्यगर्भाय नमः। ॐ तेजोरूपाय नमः। ॐ परेशाय नमः। ॐ नारायणाय नमः। ॐ कवये नमः। ॐ सूर्याय नमः। ॐ सकलजगतां पतये नमः। ॐ सौख्यप्रदाय नमः। ॐ आदिमध्यान्तरहिताय नमः। ॐ भास्कराय नमः। ॐ ग्रहाणां पतये नमः। ॐ वरेण्याय नमः। ॐ तरुणाय नमः। ॐ परमात्मने नमः। ॐ हरये नमः। ॐ रवये नमः। ॐ अहस्कराय नमः। ॐ परस्मै ज्योतिषे नमः। ॐ अमरेशाय नमः। ॐ अच्युताय नमः। ॐ आत्मरूपिणे नमः। ॐ अचिन्त्याय नमः। ॐ अन्तर्बहिः प्रकाशाय नमः। ॐ अब्जवल्लभाय नमः। ॐ कमनीयकराय नमः। ॐ असुरारये नमः। ॐ उच्चस्थानसमारूढरथस्थाय नमः। ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः। ॐ जगदानन्दहेतवे नमः। ॐ जयिने नमः। ॐ ओजस्कराय नमः। ॐ भक्तवस्याय नमः। ॐ दशदिक्सम्प्रकाशकाय नमः। ॐ सौरये नमः। ॐ हरिदस्वाय नमः। ॐ सर्वाय नमः। ॐ ऐश्वर्यदाय नमः। ॐ ब्रह्मणे नमः। ॐ बृहते नमः। ॐ घृणिभृते नमः। ॐ गुणात्मने नमः। ॐ सृष्टिस्थित्यन्त्यकारिणे नमः। ॐ भगवते नमः। ॐ एकाकिने नमः। ॐ आर्तशरण्याय नमः। ॐ अपवर्गप्रदाय नमः। ॐ सत्यानन्दस्वरूपिणे नमः। ॐ लूनिताखिलदैत्याय नमः। ॐ खद्योताय नमः। ॐ कनत्कनकभूषणाय नमः। ॐ घनाय नमः। ॐ कान्तिदाय नमः। ॐ शान्ताय नमः। ॐ लुप्तदन्ताय नमः। ॐ पुष्कराक्षाय नमः। ॐ ऋक्षाधिनाथमित्राय नमः। ॐ उज्ज्वलतेजसे नमः। ॐ ऋकारमातृकावर्णरूपाय नमः। ॐ नित्यस्तुत्याय नमः। ॐ ऋजुस्वभावचित्ताय नमः। ॐ ऋक्षचक्रचराय नमः। ॐ ऋग्धन्त्रे नमः। ॐ ऋषिवन्द्याय नमः। ॐ ऊरुद्वयाभावरूपयुक्तसारथये नमः। ॐ जयाय नमः। ॐ निर्जराय नमः। ॐ वीराय नमः। ॐ ऊर्जस्वलाय नमः। ॐ ऋषिकेशाय नमः। ॐ उद्यतकिरणजालाय नमः। ॐ विवस्वते नमः। ॐ ऊर्ध्वगाय नमः। ॐ उग्ररूपाय नमः। ॐ उज्ज्वलाय नमः। ॐ वासुदेवाय नमः। ॐ वसवे नमः। ॐ वसुप्रदाय नमः। ॐ सुवर्चसे नमः। ॐ सुशीलाय नमः। ॐ सुप्रसन्नाय नमः। ॐ ईशाय नमः। ॐ वन्दनीयाय नमः। ॐ इन्दिरामन्दिराप्ताय नमः। ॐ भानवे नमः। ॐ इन्द्राय नमः। ॐ इज्याय नमः। ॐ विश्वरूपाय नमः। ॐ इनाय नमः। ॐ अनन्ताय नमः। ॐ अखिलज्ञाय नमः। ॐ अच्युताय नमः। ॐ अखिलागमवेदिने नमः। ॐ आदिभूताय नमः। ॐ आदित्याय नमः। ॐ आर्तरक्षकाय नमः। ॐ असमानबलाय नमः। ॐ करुणारससिन्धवे नमः। ॐ शरण्याय नमः। ॐ अरुणाय नमः। ॐ श्री सूर्यनारायणाय नमः।